ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम कदा भुवन रथक्षयाणि ब्रह्म कदा स्तोत्रे सहस्रपोष्यन्दाः कदा स्तोमं वासयोऽस्य राजा कदा धियः करशिवाजरत्नाः कर्हि स्वित्तदिन्द्रयन्नृभिर्नृन् वीरैर्वीरान्नीलया आसेजयाजेन त्रिधातुगा अधिजयासि गोष्विन्द्र युम्नं स्वर्वध्ये ह्यस्मे कर्हि स्वित्तदिन्द्रयज्जरित्रे विश्वप्सु ब्रह्म कृणवः शविष्ठा कदा धियो न नियुतो युवासे कदा गोमघा हवनानि गच्छाः स गोमघाचरित्रे अश्वश्चन्द्रावाजश्रवसो अधिदेहि पृक्षाः पीपिहेशस्तुदुगा आमिन्द्रधेनुं भरद्वाजेषु सुरुचो ओरुरुच्याः तमानूनं वृजनमन्यथा आचिच्छूरो यच्छक्रविदुरो गृणीषे मा निररं शुक्रदुघस्य धेनोराङ्गिरसान् ब्रह्मणा विप्रजिन्वा। ॐ शान्तिः शान्तिः शान्तिः। हरिः ओम्।